ॐ नमः शम्भवाय च मयूभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च वन्दे देव उमापतिं सुरगुरु वन्दे जगत्कारणौ वन्दे पल्लवभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनौ वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्मो तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ गुरवे नमः। सायं पूजनार्थे ध्यानम् आवाहनं समर्पयामि। चन्दनं त्वां गन्धर्वा अघनस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोघदे सोमो राजा विद्वान् यक्ष्माद्मुच्योतु। चन्दनं समर्पयामि। अक्षदाम् अक्षन्नमे मदं लयवप्रिया अधुघदु अस्तु घदस्वभानवो विप्रानभिष्टयामदेजोजान् विन्द्रते हरि। अक्षदान् समर्पयामि। अहिरेव भोगैः प्रजेति बाहुञ्जायाम् हितिम्बरिबाधमानः हस्तघ्नोऽपि शिवान् वयोनान् पितवान् भूमान् भूमाकृशं परिपातु विश्वतः। हरिद्रादि कुङ्कुममनाना परिमल सकल सौभाग्यद्रव्याणि समर्पयामि। याः हलिनिर्जा अफला अभुग्वाजाश्च पिनेः बृहस्पतिः प्रसूदास्तानो मुञ्जन्वगुहसः श्रीवन्दिका बकुलचम्बकपाटलाब्जै पुन्नागजाति करवेलरसालपुष्पैः बिल्वप्रबाल तुलसी दलमालतीभिः त्वां पूजयामि जगदीश्वर मे प्रसीद। ऋतुकालोद्भवपुष्पं समर्पयामि। सायङ्काले महानैवेद्यं निवेदयामि।